अथ तृतीयोऽध्यायः। रत्न शर्करा वालुका पंक धूम तमो महातमः प्रभा भूमयो घनाम्बुवाताकाश प्रतिष्ठाः सप्ताधोधः तासु त्रिंशत् पंचविंशति पंचदश दशत्रि पंचोनैक नरक शतसहस्राणि पंचचैव यथाक्रमम्। नारका नित्या शुभतरलेश्या परिणाम देह वेदना विक्रियाः परस्परोदीरित दुःखाः संक्लिष्टा सुरोदीरित दुःखाश्च प्राक्चतुर्थ्याः तेष्वेक त्रि सप्त दश सप्तदश द्वाविंशति त्रयस्त्रिंशत् सागरोपमा सत्त्वानां परास्थितिः जम्बूद्वीप लवणोदादयः शुभनामानो द्वीपसमुद्राः द्विर्द्विर्विष्कम्भाः पूर्वपूर्वपरिक्षेपिणो वलयाकृतयः तन्मध्ये मेरुनाभिर्वृत्तो योजनशतसहस्रविष्कम्भो जम्बूद्वीपः भरत हैमवत हरि विदेह रम्यक हिरण्यवतैरावत वर्षाः क्षेत्राणि तद्विभाजिनः पूर्वापरायिता हिमवन महाहिमवन निषद नील रुक्मी शिखरिणो वर्षधर पर्वताः हेमार्जुन तपनीय वैडूर्य रजत हेममयाः मणिविचित्रपार्श्वा उपरि मूले च तुल्यविस्ताराः पद्म महापद्म तिगिंछ केसरी महापुण्ड्रीक पुण्ड्रीका रथास्तेषामुपरि प्रथमो योजन सहस्रायामस्तदर्ध विष्कम्भो रथः दश योजनावगाः तन्मध्ये योजनं पुष्करं तद्द्विगुणा रथाः पुष्कराणि च तन्निवासिन्यो देव्यः श्री ह्री धृति कीर्ति बुद्धि लक्ष्म्यः पल्योपमस्थितयः ससामानिक परिषत्काः गंगा सिंधु रोहित रोहितास्या हरित धरिकांता सीता सीतोदा नारी नरकांता स्वर्ण रूप्यकुला रक्ता रक्तोदाः सरितस्तन्मध्यगाः द्वयोर्द्वयोः पूर्वाः पूर्वगाः शेषास्त्वपर्गाः चतुर्दश नदी सहस्र परिवृता गंगा सिंधवादयो नद्यः भरतः षड्विंशति पंचयोजन शतविस्तारः षट्चैकोनविंशति भागा योजनस्य तद् द्विगुण विस्तारा वर्षधर वर्षा विदेहान्ताः उत्तरा दक्षिणतुल्याः भरतेरावत्योर्वृद्धिह्रासौ षट्सम्याभ्यामुत्सर्पिण्या वसर्पिणीभ्यां ताभ्यामपरा भूम्योऽवस्थिताः एक द्वि त्रि पल्योपमस्थित्यो हेमवतक हारिवर्षक देवकुर्वकाः तथोत्तराः विदेहेषु संख्येयकालाः भरतस्य विष्कम्भो जम्बूद्वीपस्य 90% द्विर्धात्की खण्डे पुष्करार्धे च प्राङ् मानुषोत्रान् मनुष्याः आर्याम्लेच्छाश्च भरतैरावत विदेहाः कर्मभूम्योऽन्यत्र देवकुरुत्तर कुरुभ्यः न स्थिति परावरे त्रिपल्योपमान्तर्मुहूर्ते त्रियग् योनिजानां च इति तत्त्वार्थसूत्रे मोक्षशास्त्रे तृतीयोऽध्यायः।